श्री स्वामी समर्थ जय जय स्वामी समर्थ श्री गुरुदेव दत्त श्री जय लाभाधिकरम दत्तस्तोत्रम या स्तोत्राच्या नित्य पठनानं यश कीर्ती जय लाभ यांची प्राप्ती होते रोज मनोभावे संकल्प करून किंवा संकल्प न करता हे स्तोत्र जर पठन केलं आपल्या जीवनातील कुठलंही संकट असेल क्लेश असेल चिंता असतील व्यथा असतील या सर्वांचं निवारण होतं रोग असल पीडा असल मुक्ती मिळेल आपल्या मनोकामना पूर्ण करणारं कल्याणकारी अहं स्तोत्र आहे चला तर स्तोत्र पठन कुया श्रीगणेशाय नमः महा, दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी समावतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामी समावतु शरणागतदीनार्तपरित्राणपरायणं नारायणं विभुं वन्दे स्मर्तृगामी समावतु सर्वानर्तहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मर्तृगामी समावतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसा भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी समावतु सर्वरोगप्रशमनं सर्वपीडानिवारणं तापप्रशमनं वन्दे स्मर्तृगामी समावतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् आपदुद्धरणं वन्दे स्मर्तृगामी समावतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकम् निःश्रेयसप्रदं वन्दे स्मर्तृगामी समावतु जयलाभयशक्कामदातुर्दत्तस्य यः स्तवं भोगमोक्षप्रदसेमं प्रपठेत्सकृति भवेत् इति श्री श्रीजयलाभादिकरं दत्तस्तोत्रं सम्पूर्णं श्रीस्वामी समर्थ श्रीगुरुदेवदत्त